Tritiya Skandaha Atavinchodhyayah 20th chapter from Sloka 41. Jagruhustadvisrishtam tam Jrimbanakyam tanum prabhoho Nidram Indriya Vikledaha Yaya Bhuteshu Drishyate Enon Chishtan Darshayanti Tamunmadam Prachakshate Ojasvantam Manyamana Atmanam Bhagavan Ajaha Sadhyan Ganan Pitriganan Parokshena Srijat Prabhu Atmasargam tam kayam Itaraf pratipedide Sadhyebhyascha pitribhyascha Kavayo yadvitanvate Siddhan Vidyadharam Shaiva Sirodhanena Sosrijat Tebhyo Dadatamatmanam Antardhanakyam
किन्नरान् किं पुरुषान् प्रत्यात्मेनासृजत् प्रभुः मानयन् आत्मनात्मानम् आत्माभासं विलोकयन् ते तु तज्जगृहुरूपम् त्यक्तं यत्परमेष्टिना मिथुनीभूय गायन्तः तमेवोषसि कर्मभिः देहेन वै भोगवता प्रयाणो बहुचिन्तया सर्गेणुपचिते क्रोधात् उत्ससर्जः तद्वपुः सर्गेणुपचिते क्रोधात् उत्ससर्जः तद्वपुः एहि यन्तामुत केशा अहयस्तेऽङ्गजगिरे सर्प प्रसर्पद क्रूरा नागा भोगोरुकन्धराः आत्मानं मन्यमानः कृतकृत्यमिवात्मभूः तदा मनुन् ससर्जान्ते
मनसा लोकभावना सोत्यसृजत् स्वीयम् पुरं पुरुषमात्मवान् तान् दृष्ट्वा ये पुरा सृष्टाः प्रशंसुः प्रजापतिम् अहो एतज्जगत् सृष्टः सुकृतं वदते कृतम् प्रतिष्ठिता क्रिया यस्मिन् साकमन्नमदामहे तपसा विद्यया युक्तः योगेन सुसमाधिना ऋषिकेशः ऋषिः हृषिकेशः ससर्जाभिमताः प्रजाः तेभ्यश्चैकैकशस्त्वस्य देहस्यांशमदादजः यत्तत् समाधियोगद्धि तपो विद्या विरक्तिमत्